भगवद्गीता। श्रीमद्भगवद्गीता। अथ त्रयोदशोऽध्यायः। अथ त्रयोदशोऽध्यायः। श्रीभगवानुवाच। श्रीभगवानुवाच। यदा भूतपृथग्भावम्। यदा भूतपृथग्भावम्। एकस्थमनुपश्यति। एकस्थमनुपश्यति। तत एव च विस्तारम्। तत एव च विस्तारम्। ब्रह्म सम्पद्यते तदा। ब्रह्म सम्पद्यते तदा। ॐ तत्सदिति। ॐ तत्सदिति। श्रीमद्भगवद्गीतासु। श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायां। ब्रह्मविद्यायां। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुनसंवादे। श्रीकृष्णार्जुनसंवादे। क्षेत्रक्षेत्रज्ञविभागयोगो नाम। क्षेत्रक्षेत्रज्ञविभागयोगो नाम। त्रयोदशोऽध्यायः। त्रयोदशोऽध्यायः।